अथ षष्ठोऽध्यायः श्री सद्गुरुरुवाच हरिवंशस्य तनयो गोपीनाथ इति श्रुतः आसीत् देववने नित्यं कृष्णं आराधयन् प्रभुं हरिवंशेन गुरुणा बाल्यात् प्रभृति पूजितं राधारंगं कृपासिन्धुं पूजयामास वैष्णवः लब्ध्वा कुलधनं देवं प्रेम भक्तिं विवर्धयन् कुर्वन् प्रतिदिनं सेवां कालक्षेपं चकारसः ज्ञानवैराग्य संयुक्तः शुद्ध भक्ति समन्वितः गोपी भावेन रसिकः पूजयामास केशवं गोपीनाथश्च भगवाने गोपीनाथ वशं गतः चकार विविधां लीलां भक्तानन्दप्रदायिनीं पामराः पण्डिताश्चापि भाग्यवन्तश्च मानवाः शिष्या भूत्वा कृष्णभक्तिं शक्रुः प्रेमवशीकृताः तस्य दर्शनमात्रेण ह्यकस्मात् बहवो नराः कृष्णभक्ता बभूवुश्च त्यक्तसंसारवासनाः यस्य सन्दर्शनादेव कृष्णभक्तिः प्रजायते स एव आचार्यवर्योगि दीक्षया किं फलं ततः दर्शनस्पर्शसल्लाप संस्कारैर्गुरुपुङ्गवाः कृष्णभक्तिं प्रयच्छन्ति परिपूर्णा स्वयं तथा अपक्वहृदया लोके कुलाचार्या वसन्ति च नानाडम्बरसंयुक्ताः शिष्यवित्तापहारिणः निरपेक्षं महाशान्तं सर्वशास्त्रार्थवित्तमं सर्वसद्गुणसम्पन्नं ज्ञानवैराग्यभूषणं कृष्णभक्ताग्रगण्यं च कृष्णभक्तिप्रदायकं दृढनिष्ठं स्वधर्मे च वैदिकाचारसंयुतं पाषण्डखण्डनं धीरं पण्डितैः परिपूजितम् लोकवेदविनिर्मुक्तं भगवद्ध्यानतत्परं निर्योगक्षेमपरमं निर्भयं निर्भरं तथा एवं बहुगुणैर्युक्तम् आचार्यं कुशलो नरः आश्रित्ये भगवद्बुद्ध्या कुर्यात् सेवामहर्निशं जन्मान्तरकृतैः पुण्यैः अनेकैः भाग्यशालिभिः एवं सद्गुणसम्पूर्णो लभ्यते वैष्णवो गुरुः केनापि पुण्यलेशेन सुप्रीतो भगवान् हरिः परोक्षकृपया नृणां ददाति आचार्यसङ्गमं सदाचार्यकटाक्षेण विशुद्धहृदयो नरः अपरोक्षं विजानाति कारुण्यं परमात्मनः यमेव वृणुते कृष्णो निर्हैतुककृपानिधिः ब्रह्मादीनां दुर्लभं तत् स प्राप्नोति परं पदं लालस्वामीति विख्यातः कश्चिदासीत् द्विजोत्तमः चचार रसिको लोके क्षत्रवृत्तिं समाचरन् वनेषु मृगयां कुर्वन् आहरन् विविधान् मृगान् लौकिकाचार परमः श्रीकृष्ण विमुखोऽभवत् यदृच्छया क्वचिद् गच्छन् गोपीनाथं ददर्श सः राधारङ्गं पूजयन्तं गोपी भावेन संयुतं नव्यैर्बहुविधैर्भावैः पूजयन्तं यथा विधि विलोक्य रसिकाचार्यं परं विस्मयमापसः पश्चात्तापेन संयुक्तो नृशंसेऽपि स्वजीवने सद्य एव महाभागः सुस्निग्धहृदयोऽभवत् विसृज्य सशरं चापं बाष्पाकुलविलोचनः प्रपेदे शरणं सोऽपि गोपीनाथपदब्जयोः
आदाय तं महाभागं आश्रिष्य प्रेम पूर्वकं सान्त्वयामास सदयं आचार्यः करुणानिधिः अव्याज कृपया ह्येवं आचार्येण बिलालितः विभिन्न हृदयो दीनः सुस्वरं प्ररुरोदसः राधारंगस्य कृपया ततस्तस्मै महात्मने दत्त्वा दशाक्षरं मन्त्रं कैङ्कर्यं च ददौ तथा क्षत्रवृत्तिं विसृज्याथ साधुवृत्तिं समाश्रितः लालस्वामी महाभागः लालदासोऽभवत्ततः यदा श्रीगुरुदेवस्य दर्शनं पादपद्मयोः तदैव भुवि मर्त्यानाम् उदेति नवजीवनम् यत्सुखं गुरुदेवस्य सर्वप्रथमसङ्गमे तत्सुखं बत केनापि विस्मर्तुं नैव शक्यते एवं हि लालदासश्च नवजीवनमेद्य सः कृष्णभक्तिरतो भूत्वा बभौ भागवतोत्तमः सुस्वरं मधुरं गायन् राधारङ्गं कृपानिधिम् उवास यमुनातीरे बृन्दारण्ये तु चिन्मये करं निधाय हृदये चिन्तयन्नात्मनो गुरुं स्मरेत् तस्योपकारं च गुरुभक्तस्त्वहर्निशं करं निधाय हृदये चिन्तयन्नात्मनो गुरुं स्मरेत् तस्योपकारं च गुरुभक्तस्तु अहर्निशम् श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्दा गोविन्दा इति श्री श्रीकृष्णप्रेमि महाप्रभु विरचितायां श्रीवैष्णवसंहितायां षष्ठभागे श्रीगोपीनाथचरितं नाम षष्ठोऽध्यायः जय बोलो प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।